ఉండేది ఇక్కడే రాజన్ బాబు అలానే చూద్దాం కదా. శివనామాల గురించి చెప్పాల్సినటువంటి అవసరం ఉంది కాబట్టి నువ్వు అప్పటి వరకు శివనామస్మరణలోనే ఉండమని చెప్పాడు. ఆ తర్వాత గోపనీయంలో అనుశాసకరణలో భీష్మ మా పితామహుడు విష్ణు సహస్రనామాన్ని ఎలా చెప్పాడు, అలాగే ఉపమన్యు మహర్షి కృష్ణ పరమాత్ముడికి ఉపదేశించినటువంటి నామాలే మనం ఈరోజు చదువుకున్నటువంటి కృష్ణ మన శివ సహస్రనామాలు. ఆ శివ సహస్రనామాలను మనందరం కూడా గురుగారందరూ కూడా మనం చదువుతూ ఉండగా మనందరం కూడా ఓ నమ శివాయ అనేటటువంటి సంపుటీకరణంతో వెచ్చవేయబడినటువంటి నామాలతో ఆ నామాల శక్తితోటి ఆ బిల్వాల యొక్క వాటికి అనుకున్నటువంటి వాళ్ళందరూ కూడా శివ సాయుధ్యాన్ని పొందడమే కాకుండా మనందరం కూడా ఆయురారోగ్య భోగభాగ్యాన్ని సంపూర్ణంగా అనుభవించి అంచెమున శివ సాహిత్యాన్ని పొందడానికి చేసినటువంటి మహాగ్రతువు ఈ మహాబిలవాలు. అరమ పార్వతీపతియే శంభో శంకర. ఓం నమః శివాయ. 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 श्रीमंत्राक्षायामि दिव्यश्री चंद्रम समर्पयामि आयने भराय पूर्वाय वंदु विष्णुये अल्लाह मरीनि काय समुद्रस्य ग्रहाय अलग्रहात् मोक्षदां समर्पयामि पुष्पै पूजयामि ओम नमः नमः ओम नमः नमः ओम रुद्राय नमः ओम वज्राय नमः ओम हिरण्याय नमः ओम जगलिंगाय नमः ओम सुवर्णाय नमः ओम सुवर्णलिंगाय नमः ओम दिव्याय नमः ओम दिव्याय नमः ओम भवाय नमः ओम भवलिंगाय नमः ओम सर्वाय नमः ओम सर्वलिंगाय नमः ओम शिवाय नमः ओम शिवलिंगाय नमः ओम शिवाय नमः ओम शिवलिंगाय नमः ओम आत्माय नमः ओम आत्मलिंगाय नमः ओम परमाय नमः ओम परमलिंगाय नमः एतस्सोऽस्य सूर्यस्य सर्वत्रसंधामयति ओम भवाय देवाय नमः ओम सर्वाय देवाय नमः ओम ईशानाय देवाय नमः ओम पशुपते देवाय नमः ओम भूताय देवाय नमः ओम रुद्राय देवाय नमः ओम देवाय देवाय नमः ओम महतो देवाय नमः ओम भवस्य देवसुते नमः ओम सर्वस्य देवसुते नमः ओम ईशानस्य देवसुते नमः ओम पशुपते देवसुते नमः ओम रुद्रस्य देवसुते नमः ओम उग्रस्य देवसुते नमः ओम देवस्य देवसुते नमः ओम महतो देवसुते नमः ओम नमः शिवाय ओम शिवाय नमः ओम महेश्वराय नमः ओम शंकराय नमः ओम शांकराय नमः ओम सिद्धेश्वराय नमः ओम महादेवाय नमः ओम देवाय नमः ओम सोमनाथाय नमः ओम विष्णुवाय नमः ओम श्रीकृष्णाय नमः అందరూ కలపాలి టైం. ओम श्रीकृष्णाय नमः ओम वत्सलाय नमः ओम भवाय नमः ओम सर्वाय नमः ओम लोकेशाय नमः ओम श्रीकंठाय नमः ओम स्वात्मिकाय नमः ओम पुत्राय नमः ओम कपालने नमः ओम कामाय नमः ओम अक्षरासुरसुराय नमः ओम गंगाधराय नमः ओम भवाकाक्षाय नमः ओम कपकालाय नमः ओम भुवनाधरे नमः ओम भीमाय नमः ओम वज्रस्त्राय नमः ओम भगवाय नमः ओम जटाधराय नमः ओम कैलासवासिने नमः ओम नवजने नमः ओम कठोराय नमः ओम त्रिपुरान्तकाय नमः ओम प्रशांताय नमः ओम शम्भारूढाय नमः ओम भस्मोद्धुरेशिराय नमः ओम सामप्रियाय नमः ओम स्वरमयाय नमः ओम ह्रीमप्पये नमः ओम गिरियाधार गिरियरूपं गिरियं गिरियवत्यं हरेशं गिरियराजसेकं गिरापणं ओम युगाकार विकारिकयुगयुगनायं हरेशं गिरियराजसेकं गिरापणं ओम दोषकं मंगलजनं जडामण्डलं जलं कर्पूरगौरगौरीशं एकविलं गिरापणं ओम सुरावासं जनावासं योगीशं योगिपुङ्गवं योगदा योगिनां भीमं एकविलं गिरापणं ओम वर्तमानं समं सत्सं नका
శ్రీమాత్రం ఓం భోక్తారం భోజనం భోజ్యం ఏకాలం యజమానం కారణం కారణం విష్ణుం ఏకవిధం नमो राजा प्रणनादि पुनादुमा जातवेदामोद्येन्द्यापुनादु आज्ञां विजोमाजेदां दक्षिणायां दिशमासा सरोवर्गेदां लीज्ञां दिशमहाशवो वर्गेदां लीज्ञां दिशाभोषदयो अस्पदयो माजेदां ओधायां दिशेज्ञः संवत्सरो यज्ञपतिर्मार्जयदाम् हरे भागेभ्यो माजेदां पवित्रो वा सर्वावस्थानतोऽपि वा स्मरेत् सामनीषां वाक्याभ्यन्तरस्तुतिः सर्वारिष्टशान्तिरस्तु देवसुच्य महापुण्यः वाचनमन्त्रजप दक्षिणा मनसोत्साह परिमित हिरण्यं तुभ्यमहं संप्रददे नमः आस्तो आत्मदे प्रदियामि यस्मान् स्वावेश्वरमेवो भवानः यत्वेव हे प्रजितं न दृढस्वसन्न येति विपदेशं विदस्पदे वासो आत्मदे शक्मया सकुं सदा ते शक्षीम हिरण्मया गातुमित्याह आवहक्षेमोपयोगे वर्णो युगायुराजस्वस्ति निस्तदानः अमेवः वास्तो आत्मदे विश्वारूपाण्या विजन् सखा सुसेवयेधिनः शुभगं शुभं शुभगं शुभं शुभगं शुभं పెట్టారండి పౌరు పోతుంది ఇలా పంపు దీపాలు पूर्वोक्तये विनोदार्थं रक्षासूत्रसमर्पणं करिष्ये रक्षासूत्रमानीय क्षीरेण प्रक्षाल्य रक्षासूत्र ओम भूः यज्ञोपवीतं प्रतिष्ठापयामि ओम भुवः यज्ञोपवीतं प्रतिष्ठापयामि ओम स्वः यज्ञोपवीतं प्रतिष्ठापयामि ओम भूर्भुवः यज्ञोपवीतं प्रतिष्ठापयामि नमोऽस्तु सर्वेभ्यो एकेभ्यो पृथिवीमनो ये अन्तरिक्षे सर्वेभ्यो नमः रक्षासूत्रादिसहिते यज्ञोपवीतादिदेवतायै नमः ध्यायामि आवाहयामि नवरत्नसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि आपोहिष्ठामि अभुस्तानपूज्ये तथा तमः सहेरणाय नक्षत्रे योगस्वतमोदस्तस्य भार्यते नमः कुशदेव मातरः तस्मान्नमामभूयस्य क्षया जन्मदा आपोजयः रक्षासूत्रादिसहित यज्ञोपवीतादिदेवतायै नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि अभिवस्त्रादाशवसमागच्छामि धेनो सुखाः पूयमानाः अभियन्त्रामस्तवे वस्त्रार्थमक्षतां समर्पयामि नवमीकं परमपवित्रं प्रजापतेरक्षायं पुरस्तारु आयुष्यमहिं रक्षासूत्रादिसहित यज्ञोपवीताधिदेवतायै नमः शुद्धो वस्त्रार्थम् अक्षतां समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेरक्षायं पुरस्तारु आयुष्यमहिं प्रथमं शुभ्रं यज्ञोपवीतं परमस्तु तेजः रक्षासूत्रादिसहित यज्ञोपवीताधिदेवतायै नमः यज्ञोपवीतं समर्पयामि गन्धद्वारं दुरादर्शां चविष्टाग्रेषणीयं ईश्वरीं सर्वभूतानां कामिकोपक्वये श्रियं दिव्यश्रीं चन्दनं समर्पयामि आयने दुरायने दोर्वाणोहं विष्णुनीः अजाचट्टरीः काणिसमुद्रशेखरायने मरकरणार्थम् अक्षतां समर्पयामि पूजयामि ओम महामन्तेशाय नमः ओम महासूक्ष्मेशाय नमः ओम महाशिवोत्तमेशाय नमः ओम महाकेतरेत्रेशाय नमः ओम महाकेतरुद्रेशाय नमः ओम महात्रिमूर्ति समर्पयामि समर्पयामि आत्मप्रदक्षिण नमस्कारान् समर्पयामि अनेन भगवान् सर्वात्मकः सर्वं श्री एतत्फलं रक्षासूत्रादिसहित यज्ञोपवीतादिदेवतार्पणमस्तु
रक्षासूत्र से वैष्णवमिदान देवता प्रसादं सहस्रागंधानि शतमानं भवति शताय पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति संभृतं वत्स्वपावृणाचरपाय दिवस्यवे నాకే తెలీదు. इंद्राग्नियमनयुक्तिवर्णवायुकुबे ईशानादिपरिस्थिते लोकालोकाचल पर्वतवलयुते लवणे क्षुसुरादर्शितक्षीरस्वादूतकादि सप्तान्नपरिवृते जम्बूप्रक्षतुशत्रं यशाकाशामयि पुष्कराख्याः सप्तद्वीपान्तरद्वीपिते माहेन्द्रमलये सह्य सुखीमवद्विन्ध्याद्रिपादयात्रादि सप्तकुलपर्वतविराजिते पतङ्गहिरण्यमाल्यमन्तकिष्किन्धर्ष्य पांचाल गौड़ मलयाळ सिंहल द्रविड़ द्राविड़ कर्नाटक राट मराठ बानाट बंगाल बाण्य पुलिंधांध्र होन चवन कुरुभोज गांधार विदेह विदर्भ मर्पर बालिक केकय कौशल किंतल कुरात सुषेण कोंकण टंकण मच्च मैंदव बालाचर गुर्जराज मलयालांध्र कीनी महाकीनी सारुलते दिनाट दशार्णे षट्पंचाशत् देश भाषण विशिष्टित समस्त भूमि मालकै विचित्रिते सुमेरुनिषद हेमकूट हिमवद्विन्ध्याचलानां हरिवर्षकिं पुरुषयो दक्षिणे कर्मभूमौ कुलमेरो दक्षिण दिग्भागे मलयाचलादुत्तरे प्रत्येकं नवसहस्रयोजन विस्तृत जम्बूद्वीपे अंगभंग कलिंग काश्मीर काम्भोज कामरूप सौवीर सौराष्ट्र महाराष्ट्र मगध मालव नेपाल चोरल केरल पांचाल गौड़ मलयाळ सिंहल द्रविड़ द्राविड़ कर्नाटक राट मराठ बानाड़ बंगाल बाण्य पुलिंधांध्र होम चमन गुरुभोज गांधार विदेह विदर्भ बर्बर बालिक केकय कौशल कुंतल कुलाद शंकण शंकण मत्य मैंदव अस्य भगवतो देवदेवस्य श्री पार्वती परमेश्वरस्य सान्मृत पार्वती कन्यादानमहं करिष्ये कन्यां जनक संपन्नां कन्याधर्मैर्विवाहं दास्यामि शम्भवेद्यं शुभलोके ओम
ఇటు చూడండి సతీష్ గారు. ప్రజాపతి శ్రియాం యశః ముష్కయోరదదాత్సవం కామస్య తృప్తిమానందం తస్యాజ్ఞే భాజేహమా మోద ప్రమోద ఆనంద ముష్కయోర్నిహితః సపః తృత్వేవ కామస్య తృప్యాణి దక్షిణానాం పరిగృహే మనసచ్చిత్తమాగూఢం రాజసత్యమసీమహి సూనాగుప్తూపమస్య మయి శ్రీ శ్రేయామయి రాహస్యాత్రవతు శ్రీ కుమారో రాశీ విద్యనిగుంసి ప్రియే ప్రియా ఏవం భగస్య విద్యాని యజ్ఞస్య కామ్యః ప్రియః తదానీత్యగ్నిర్వధతి తదేతి వాయురాహతతు అంతేని సత్యం చంద్రమాః ఆదిత్య సత్యమోనితి ఆపస్తత్సమాధనం యశో యజ్ఞస్య దక్షిణా ప్రియామోదాన సమృద్ధిరా ఇటు చూడండి. आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति एवं वेद गोपामायतनं वेद आयतनवान् भवति चन्द्रमा वा पामायतनम् आयतनवान् भवति यच्चन्द्रमसः आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमसः आयतनम् आयतनवान् भवति एवं वेद गोपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा पामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा पामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद यो आयतनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति किन्तग्निष्णोर्परमाहुः कादित्यं परायणम् एको यद्धारयद्देवः रेजति रोदसी बुधे वाताद्विष्णोर्बलबाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् राजाधिराजाय प्रसीयसायिने नमोऽयं वै ईश्वरणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु मयि सभान् प्रेच्छन्ति तयेनं पुरस्सुवन्ति राज्याय देवसूराजा भवति सोमो वा एतस्य राज्यमादत्ते यो राजा सम्राज्यो वा सोमेन एस्ते देवसुवामेतानि अभिगुंसि भवन्ति एतावन्तो वै देवानागुं सभाः तयेवास्मै सभान् प्रेच्छन्ति तयेनं पुनः सुवन्ति
राज्याय देवसूराया भवति छत्रं धारयामि चामरं वीजयामि नृत्यं दर्शयामि एतं श्रावयामि చాలా ఇంకా